ओंकारोबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तम्। बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थ स्कंध अष्टाविंशोऽध्याय। पुरंजनकर नारी जन्म लाभ एवं अभिज्ञातंक उपदेश फल मुक्ति। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयो मुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखात् द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। नारद उवाच सैनिका भयनाम्नोजे बर्हिष्मन् दुष्टकारिण प्रज्वारो कालकन्याभ्यां विचेरुरवनिमिमाम्। त एकदा तुरभसा पुरञ्जनपुरीं नृप रुरुधु भौमभोगाढ्यां जरत्पन्नगपालिताम्। कालकन्या विबुभुजे पुरञ्जनपुरं बलात् जयाभिभूतः पुरुषः सद्यो निस्सारतां यात्। तयोपभुज्यमानां वै जवनाः सर्वतो दिशं द्वार्भिः प्रविश्य सुभृशं प्रार्थयन् सकलां पुरीं। तस्यां प्रपीड्यमानायाम् अभिमानी पुरञ्जन अवापोरो विधां तापान् कुटुम्बी ममताकुलः। कन्योपगूढो नष्टश्रीः कृपणो विषयात्मकः नष्टप्रज्ञो हृतैश्वर्यो गन्धर्वजवनैर्बलात्। विशीर्णां स्वपुरीं वीक्ष्य प्रतिकूलान् अनादृतान् पुत्रान् पौत्रानुगामात्यान् जायन्त गतसौहृदाम्। आत्मानं कन्ययाग्रस्तं पञ्चालनरिदूषितान् दुरन्तचिन्तामापन्नो न लेभे तत्प्रतिक्रियाम्।
कामानभिलषन् दीनो जातजामांश्च कन्यया विगतात्मगतिस्नेह पुत्रोदारांश्च लालयन् गन्धर्वजवनाक्रान्तां कालकन्योपमर्दितां हातुं प्रचक्रमे राजा तां पुरीं मणिकामतः भयनाम्नोऽग्रजो भ्राता प्रज्वारः प्रत्युपस्थितः ददाह तां पुरीं कृष्णां भ्रातुः प्रियचिकीर्षया तस्यां सञ्जह्यमानायां सपौरः सपरिच्छदः कौटुम्बिकः कुटुम्बिन्या उपातकृतसन्वयः जवनोपरुद्धाय तनो ग्रस्तायां कालकन्यया पूर्ज्यां प्रज्वारसंस्नुष्टः पुरपालो नतः न शेके शोभितुं तत्र पुरुकृच्छ्रूपेषु वैपतु गन्तुमिच्छततो वृक्ष कोटरादिवसानलात् शिथिलावयवो जरिः गन्धर्वैर्हृतपौरुषः जवनैर्हरिभिराजन् उपरुद्धोरुरोधः दुहितृः पुत्रपौत्रांश्च जामी जामातृपार्षदान् स्वत्वावशिष्टं यत्किञ्चित् गृहकोशपरिच्छदम् अहं ममेति स्वीकृत्य गृहेषु कुमतिर्गृही दध्यौ प्रमदयादीनौ विप्रयोगोपस्थिते लोकान्तरं गतवती मयन्यथा कुटुम्बिनी वर्तिष्यते कथं तेषा बालकाननुशोचति न मय्यनाशिते भुङ्क्ते नाश्नाते स्नाति मत्परा मयि रुष्टे सुसन्त्रस्ता भर्त्सते यद्वाग्भयात् प्रबोधयति मा विज्ञं वियुषिते शोककर्षिता वर्त्मयि तत् गृहमेधीयं वीरशूरपि नेष्यति कथं नु दारकादीना दारकीर्वापरायणा वर्तिष्यन्ते मयि गते भिन्ननावैवो दधौ एवं कृपणया बुद्ध्या शोचन्तं मतदर्हणं ग्रहीतुं कृतधीरेण भयनामभ्यपद्यत पशुवत् जवनैरेष नीयमानः शोकं क्षयम् अन्वद्रव्यन् अनुपथा शोचन्तो भृशमातुरः पुरीं विहायोपगत उपरुद्धो भुजङ्गमः यदा तमेवानुपुरी विशीर्णा प्रकृतिं गता विकृष्यमाणः प्रसभं जवनेन बलेयसा नाविन्दत्तमसाविष्टः सखायं सुहृदं पुरः तं यज्ञपशवोनेन संगप्ताजो दयाळुना कुठारैश्चिन्तिदुः वृद्धा स्वनन्तोम् इवमश्रत अनन्तपारे तमसि मग्नो नष्टश्रुतिः समा शाश्वतीरनुभूयार्तिं प्रमदा सङ्गदूषितः तामेव मनसा गृह्णन् बभुव प्रमोदोत्तमा अनन्तरं विदर्भस्य राजसिंहस्य वैश्मने उपजेमे वीर्यपणां वैदर्भीं मलयध्वज निर्जित्य राजन्यान् पाण्ड्यः परपुरञ्जय तस्यां स जनयाञ्चक्र आत्मजामसिते क्षणां जव्यस सप्तसुतान् सप्तद्रविडभूभृतः एकैकस्याभवत्तेषां राजन्नर्बुदमर्बुदं भोक्ष्यते यद्वंशधरेर्मही मन्वन्तरं परम् अगस्त्य प्राक् दुहितरम् उपजेमे धृतव्रतां यस्यां दृढच्युतो जात इद्मोवाहात्मजो मुनिः विभज्य तनयेभ्यस्तां राजर्षिर्मलयध्वज आरिराधयिषु कृष्णं स जगामो कुलाचलम् हित्वा गृहान् सुतान् भोगान् वैदर्भीमतिरेक्षणा अन्नो धावत पाण्डेशं
ज्योत्स्नैव रजनीकरम् तत्र चन्द्रवसा नाम ताम्रपर्णी बटोदका तत्पुण्यशल्यनित्यम् उभयत्रात्मनो मृजन् कन्दाष्टिभिर्मूलफलैः पुष्पपर्णैस्तृणोदकैः वर्तमान शनैर्गात्र प्रदर्शनं तपास्थितः शीतोष्णवातवर्षाणि ह्युत्पिपासे प्रियाप्रिये सुखदुःखे इति द्वन्द्वान् अजयत् समदर्शनः तपसा विद्यया पक्व कषायो नियमैर्जमैः जुजुजे ब्रह्मण्यात्मानं विजिताख्या नीलाशयः आस्ते स्थाणुरवैकत्र दिव्यं वर्षशतं स्थिरः वासुदेवे भगवती नान्यद्वेदोद्वहन् रतिम् सव्यापकतयात्मानं व्यतिरिक्ततयात्मनि विद्वान् स्वप्न इवामर्ष साक्षिणं विररामः साक्षात् भगवतत्वेन गुरुणा हरिणा नृप विशुद्ध ज्ञानदीपेन स्फुरता विश्वतोमुखम् परे ब्रह्मणि चात्मनं परं ब्रह्म तथात्मनि वीक्ष्यमाणो विहायेषाम् अस्मादुपररामः पतिं परमधर्मज्ञं वैदर्भीमलयध्वजं प्रेम्णा पर्यचरद्धित्वा भोगान् सा पतिदेवता चिरवासा व्रतक्षामा वेणीभूत शिरोरुहा बभावूप पतिं शान्ता शिखाशान्तम् इवानलम् अजानति प्रियतमं जदोपरतमङ्गना सुस्थिरारासनमासाद्य यथा पूर्वम् उपाचरत् यदा नोपलभे ताङ्घ्रान् वृषाणं पत्युरर्चति आसीत् संविघ्नं हृदया जुषभ्रष्टा मृगी यथा आत्मानं शोचति दीनम् अबन्धुं विक्लवाश्रुभिः स्तनावासित्य विपिने सुस्वरं प्ररुरोदसा उत्तिष्ठोत्तिष्ठ राजर्षे इमामुदधि मेखलां दस्युभ्यः क्षत्रबन्धुभ्यो बिभ्यतिं पातुमर्हसि एवं विलपति बाला विपिनेनु गतापतिं पतिता पादयोर्भूर्भुरुदत्य शून्यवर्तयत् चितिं दारुमयीं चित्वा तस्यां पत्युः कळेबरम् आदित्य चानुमरणे विलपन्ति मनोदधे तत्र पूर्वतरः कश्चित् सखा ब्राह्मण आत्मवान् शान्तयन् बल्गुना धाम्ना तामाह रुदतिं प्रभो ब्राह्मणोवाच का त्वं कस्यासि को वायं स्वयानोजस्य शोचसि जानासि किं सखायं मां येनाग्रे विजतर्थः अपि स्मरसि चात्मानम् अभिज्ञातः सखं सखे हित्वा मां पदं अन्विच्छन् भौमो गोरतो गतः हंसावहं च त्वं चार्य सखायो मानसायनौ अभूतामन्तराबोकः सहस्रपरिवत्सरान् स त्वं विहाय मा बन्धो गतो ग्राम्यमतिर्महिं विचरं पदमद्राक्षि कयाचिन्निर्मितं स्त्रिया पञ्चरामं नवद्वारम् एकपालं त्रिकोष्ठकं षट्कुलं पञ्चवीपणं पञ्चप्रकृतिस्त्रीधवम् पञ्चेन्द्रियार्थ आरामा द्वारः प्राणा नवप्रभो तेजो अवन्नानि कुष्ठानि कुलम् इन्द्रियसङ्ग्रह विपणस्तु क्रियाशक्ति भूतप्रकृतिरव्यया शक्त्यधीश पुमांस्त्वत्र प्रविष्टो नावबुध्यते तस्मिंस्त्वं रामया सृष्टो रममाणो श्रुतस्मृति तत्सङ्गादिदृशिं प्राप्तो दशां पापी असिं प्रभो
न त्वं विदर्भदुहिता नायं विरः सुहृत्तव न पतिंस्त्वं पुरञ्जन्या रुद्धो नवमुखे जया माया हेषा मया सृष्टा यत्पुंमांसं स्त्रियं सतीं मन्यसे नुभयं यद्वै हंसौ पश्यावयोर्गतिम् अहं भवान् न चन्यस्त्वं त्वमेवाहं विचक्षुभो नौ पश्यन्ति कवयः छिद्रं जातुमनागपि यथा पुरुष आत्मानम् एकम् आदर्शचक्षुषो द्विधा भूतम् अवक्ष्येत तथैवान्तरमावयोः एवं स मानसो हंसेन प्रतिबोधितः स्वस्तस्तद्व्यभिचारेण नष्टा महापमुनः स्मृतिः बर्हिस्मन्नेतदध्यात्मं पारोक्षेण प्रदर्शितं यत्परोक्षो प्रियो देवो भगवान् विश्वभावनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने अष्टाविंशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेः अपि मते भ्रमं जते शुद्धं वशुद्धं वा मम दोषो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।